दशमस्कन्धः अथ द्विपञ्चाशत्तमोऽध्यायः 52nd chapter from sloka 26. सर्वेत्यासितापाङ्गीं वैदर्भीं दुर्मणा भृशम् व्याप्तं द्विजं कच्चित् कृष्णाय प्राहिणोद्धृतम् समभ्येत्य प्रतीहारैः प्रवेशितः राज्यं पुरुषम् आसीनं काञ्चनासने ब्रह्मण्यदेवः तमवरुह्य निजासनात् अर्हयाञ्चक्रे यथात्मानं दिवौकसः उत्तवन्तं विश्रान्तम् उपगम्य सतां गतिः विषन् पादो अव्यग्रस्तमपृच्छत् द्विजवरश्रेष्ठ धर्मस्ते वृद्धसम्मतः अतिकृच्छ्रेण सन्तुष्टमनसः सदा यर्हि वर्तेत ब्राह्मणः येन केनचित् मानस्वधर्मात् स हि अस्याखिल कामधुक् अहीयमानः
त्रिलोकान् आप्नोत्यपि सुरेश्वरः असन्तुष्टः सकृतोऽन्तान् आप्नोति सुरेश्वरः असन्तुष्टः सकृतोऽन्तान् आप्नोत्यपि सुरेश्वरः किञ्चनोऽपि सन्तुष्टः शेते सर्वाङ्गविज्वरः किञ्चनोऽपि सन्तुष्टः शेते सर्वाङ्गविज्वरः अकिञ्चनोऽपि सन्तुष्टः शेते सर्वाङ्गविज्वरः असन्तुष्टः सकृतोऽन्तान् आप्नोत्यपि सुरेश्वरः अकिञ्चनोऽपि सन्तुष्टः शेते सर्वाङ्गविज्वरः विप्रान् स्वलाभसन्तुष्टान् साधून् भूतसुहृत्तमान् विभ्रान्तलाभसन्तुष्टान् साधून् भूतसुहृत्तमान् विभ्रान्तलाभसन्तुष्टान् साधून् भूतसुहृत्तमान् निरहङ्कारिणः शान्ता नमस्ये शिरसा सकृत् निरहङ्कारिणः शान्ता नमस्ते शिरसा सकृत् निरहङ्कारिणः शान्ता नमस्ते शिरसा सकृत् विभ्रान्तलाभसन्तुष्टान् साधून् भूतसुहृत्तमान् निरहङ्कारिणः शान्ता नमस्ते शिरसा सकृत् कुशलं ब्रह्मन् राजतो यस्य हि प्रजाः कच्चिद्वक्कुशलं ब्रह्मन् राजतो यस्य हि प्रजाः कच्चिद्वक्कुशलं ब्रह्मन् राजतो यस्य हि प्रजाः वसन्ति विषये पाल्यमानाः स मे प्रियः तं वसन्ति विषये पाल्यमानाः स मे प्रियः सुखं वसन्ति विषये पाल्यमानाः स मे प्रियः कच्चिद्वक्कुशलं ब्रह्मन् राजतो यस्य हि प्रजाः सुखं वसन्ति विषये पाल्यमानाः स मे प्रियः समागतो दुर्गं निस्तीर्येह यदिच्छया यस्तमागतो दुर्गं निस्तीर्येण यदिच्छया यस्तमागतो दुर्गं निस्तीर्येण यदिच्छया सर्वं नो ब्रूह्य गुह्यं चेत् किं कार्यं करवामते सर्वं नो ब्रूह्य गुह्यं चेत् किं कार्यं करवामते सर्वं नो ब्रूह्य गुह्यं चेत् किं कार्यं करवामते यतस्मागतो दुर्गं निस्तीर्येण यदिच्छया सर्वं नो ब्रूह्य गुह्यं चेत् किं कार्यं करवामते एवं सम्पृष्टः ब्राह्मणः परमेष्टिना एवं सम्पृष्टः ब्राह्मणः परमेष्टिना एवं सम्पृष्टः ब्राह्मणः परमेष्टिना गृहीतदेहेन तस्मै सर्वम् अवर्णयत् लीलाविहितदेहेन तस्मै सर्वमवर्णयत् लीलाविहितदेहेन तस्मै सर्वमवर्णयत् एवं सम्पृष्टः ब्राह्मणः परमेष्टिना लीलाविहितदेहेन तस्मै सर्वमवर्णयत् रुक्मिण्युवाच रुक्मिण्युवाच कृत्वा गुणान् भुवनसुन्दरशृङ्गतां ते शुद्धागुणान् भुवनसुन्दरशृङ्गतां ते शुद्धागुणान् भुवनसुन्दरशृङ्गतां ते निर्मुच्यकर्णविवरैः अरतोऽङ्गतापम् निर्विश्य कर्णविरलैः हरतोऽङ्गतापम् निर्विश्य कर्णविरलैः हरतोऽङ्गतापम् दृशिमताम् अखिलार्थलाभम् रूपं दृशान् ऋषिमतामखिलार्थलाभम् रूपं दृशान् ऋषिमतामखिलार्थलाभम् अच्युता विशति चित्तमपत्रपं मे यक्षुधा विशति चित्तमपत्रपं मे
तय्यच्युता विशति चित्तमपत्रवं मे ऋक्विण्यवाच शुद्धा गुणान् भुवनसुन्दरसम्पदान्ते निर्विश्य कर्णविवरैः हरतोऽमृतावम् रोगं दृशां कृषिमतामखिलार्थलाभम् त्वय्यच्युता विशति चित्तमपत्रवं मे मुकुंद महती कुलशील रूप विद्या वयोद्रविनदामभिर् आत्मतुल्यम् मुकुन्दमहते कुलशीलरूपविद्या वयोद्रविनदामभिरात्मतुल्यम् मुकुन्दमहते कुलशीलरूपविद्या वयोद्रविनदामभिरात्मतुल्यम् कुलपतिं कुलवती न वृणीत कन्या धीरापतिं कुलवतेन वृणीतकन्या धीरापतिं कुलवतेन वृणीतकन्या नृसिंहनरलोकमनोभिरामम् मुकुन्दमहते कुलशीलरूपविद्या वयोद्रविनदामभिरात्मतुल्यम् धीरापतिं कुलवतेन वृणीतकन्या कालेन सिंहनरलोकमनोभिरामम् भवान् खलु वृतः पतिरङ्गजायाम् तन्मे भवान् खलु वृतः परिरङ्गजाया तन्मे भवान् खलु वृतः परिरङ्गजाया आत्मार्पितश्च भवतोऽत्र विभो विधेहि आत्मार्पितश्च भवतोऽत्र विभो विधेः आत्मार्पितश्च भवतोऽत्र विभो विधेः मावीरमागमभिमर्शतु चैद्य आराद मावीरभागमभिमर्शतु चैद्य आराध मावीरभागमभिमर्शतु चैद्य आराध गोमायुवनृगपतेर्बलिमम्बुजाक्ष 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 तन्मे भवान् खलु वृतः पतिरङ्गजाया आत्मार्पितश्च भवतोऽत्र विभो विधेः मावीरभागमभिमर्शतु चैद्य आराध गोमायुवनृगपतेर्बलिमम्बुजाक्ष दत्तनियमव्रतदेव विप्रगुरुवर्चनादिविरलं भगवान् परेशः दत्तनियमव्रतदेव विप्रगुरुवर्चनादिविरलं भगवान् परेशः दत्तनियमव्रतदेव विप्रगुरुवर्चनादिविरलं भगवान् परेशः आराधितो यदि गदाग्रज इत्यपाणिम् आराधितो यदि गदाग्रजेत्यपाणिम् आराधितो यदि गदाग्रजेत्यपाणिम् नातु मेन दमघोषसुतादयोन्ये गृह्णातु मेन दमघोषसुतादयोन्ये गृह्णातु मेन दमघोषसुतादयोन्ये दत्तनियमव्रतदेव विप्रगुरुवर्चनादिविरलं भगवान् परेशः आराधितो यदि गदाग्रजेत्यपाणिम् गृह्णातु मेन दमघोषसुतादयोन्ये विनित्वमजितोद्वहने विदर्भान् विनित्वमजितोद्वहने विदर्भान् विनित्वमजितोद्वहने विदर्भान् समेत्य पृतनापतिभिः परीतः गुप्तसमेत्य पृतनापतिभिः परीतः गुप्तसमेत्य पृतनापतिभिः परीतः चैद्यमगरेन्द्रबलं प्रसह्य निर्मज्यतेन्द्रबलं प्रसह्य निर्मज्यतेन्द्रबलं प्रसह्य राक्षसेन विधिनोद्वह वीर्यशुल्काम्
राक्षसेन विधिनोद्वह वीर्यशुल्का राक्षसेन विधिनोद्वह वीर्यशुल्का शोभाविनिर्मलविदोद्वहने विदर्भान् गुप्तः समेत्य पृतनापतिभिः परीतः निर्मध्यते गमगजेन्द्रफलं प्रसद्य मां राक्षसेन विधिनोद्वह वीर्यशुल्कान् पुरान्तरचरीम् अनिहत्य बन्धून् अन्तःपुरान्तरचरीमनिहत्य बन्धून् अन्तःपुरान्तरचरीमनिहत्य बन्धून् त्वामुद्वहे कथमिति प्रवदाम्युपायम् त्वामुद्वहे कथमिति प्रवदाम्युपायम् त्वामुद्वहे कथमिति प्रवदाम्युपायम् पूर्वोऽद्युरस्ति महती कुलदेवी यात्रा पूर्वेद्युदस्ति महती कुलदेवी यात्रा पूर्वेद्युदस्ति महती कुलदेवी यात्रा यस्यामहे नववधूर्गिरिजन्मुपेयात् यस्यामहेन्नववधूर्गिरिजामुपेयात् यस्यामहेन्नववधूर्गिरिजामुपेयात् अन्तःपुरान्तरचरीमनिहत्य बन्धून् त्वामुद्वहे कथमिति प्रवदाम्युपायम् पूर्वेद्युरस्ति महती कुलदेवी यात्रा यस्यामहेन्नववधूर्गिरिजामुपेयात् यस्याङ्घ्रिपङ्कजरजस्नपनं महान्तो यस्याङ्घ्रिपङ्कजरजस्नपनं महान्तो यस्याङ्घ्रिपङ्कजरजस्नपनं महान्तो सद्युमापतिरिवात्मतमोपहत्ये वाञ्छद्युमापतिरिवात्मतमोपहत्ये भुजाक्षनलभेय भवत्प्रसादम् यद्यम्बुजाक्षनलभेय भवत्प्रसादम् यद्यम्बुजाक्षनलभेय भवत्प्रसादम् यस्यामसून्द्रतकृशांशतजन्मभिः स्यात् यस्यामसोन्द्रतकृशांशतजन्मभिः स्यात् यस्यामसोन्द्रतकृशांशतजन्मभिः स्यात् यस्याङ्घ्रिपङ्कजरजस्नपनं महान्तो वाञ्छद्युमापतिरिवात्मतमोपहत्ये यद्यम्बुजाक्षनलभेय भवत्प्रसादम् यस्यामसोन्द्रतकृशांशतजन्मभिः स्यात् ब्राह्मण उवाच ब्राह्मण उवाच ब्राह्मण उवाच ते गुह्य सन्देशाय दुदेव मया हृताः इत्येते गुह्यसन्देशाय दुदेव मया हृताः इत्येते गुह्यसन्देशाय दुदेव मया हृताः कर्तुं यच्चात्र क्रियतां तदनन्तरम् कर्तुं यच्चात्र क्रियतां तदनन्तरम् विमृश्यकर्तुं यच्छात्र क्रियतां तदनन्तरम् ब्राह्मण उवाच इत्येते गुह्यसन्देशाय दुदेव मया हृताः विमृश्यकर्तुं यच्छात्र क्रियतां तदनन्तरम् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिणी उद्वाहः प्रस्तावे द्विपञ्चाशत्तमोऽध्यायः उत्तरार्धे रुक्मिणी उद्वाहः प्रस्तावे पञ्चाशत्तमोऽध्यायः